वैयाकरणः पाणिनिः। अष्टाध्यायी इति संस्कृतव्याकरणस्य सर्वोत्तमः ग्रन्थः। तस्य रचयिता पाणिनिः महान् वैयाकरणः। किन्तु तस्य बाल्ये सः अतीव मूढः आसीत् इति एका कथा प्रचलिता। ज्ञातुमिच्छन्ति वा सर्वे? बाल्ये पाणिनिः तस्य गुरोः आश्रमे अध्ययनं करोति स्म। किन्तु सः अतीव मन्दमतिः। तस्य मित्राणि अपि तम् उपहसन्ति स्म। एकदा तस्य गुरुः अपि तस्मै अतीव अक्रुध्यत्। सः पाणिनिम् अवदत्, निर्गच्छ मम आश्रमात्। दुःखितः पाणिनिः आश्रमात् निरगच्छत्। सः सर्वत्र अटत्, वनेषु अभ्रमत्। अन्ते सः शङ्करस्य कठोरां तपश्चर्यां कर्तुम् आरभत। तेन शिवः प्रसन्नः। सः पाणिनिम् अपृच्छत्, वद वत्स, किमिच्छसि? पाणिनिः झटिति उदकरत्, हे महेश्वर, भाषायाः ज्ञानं देहि मह्यम्, येन अहं बुद्धिमान् भवामि। कदा? नृत्तावसाने नटराजराजो ननादढक्कां नवपञ्चवारम् उद्धर्तु कामः सनकादिसिद्धान् एतद्विमर्शे शिवसूत्रजालम्। महेश्वरः शङ्करः 14 वारं तस्य डमरुं ननाद। तस्मात् पाणिनिः 14 माहेश्वरसूत्राणि अलभत। तेषु संस्कृतस्य सर्वे वर्णाः सन्ति। प्रबुद्धः पाणिनिः तेषां साहाय्येन अष्टाध्याय्याः रचनाम् अकरोत्। कानि तानि सूत्राणि? अ इ उण्, ऋर्लुक्, ए ओम्, ऐऔच्, हयवरट्, लण्, ञमङणनम्, झभञ्, घडधश्, जबगडदश्, खफछठथचटतव्, कपै, शषसर्, हल्।